श्री महागौरी देव्यै नमः। अथ श्री महागौरी स्तोत्रम्। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढ़े श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढ़े श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्।
ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढ़े श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहं। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढ़े श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां
महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो, ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं, पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां, प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां, सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो, ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं, पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां, प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां, सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी,
ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओं नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओं नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां
कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां
नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं
सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओं नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओं नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा।
या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोगृह्यौ च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ।